अथ चतुश्चत्वारिंशः सर्गः। विसृज्य तु सुहृद्वर्गं बुद्ध्या निश्चित्य राघवः, समीपे द्वास्थमासेन मिदं वचनमब्रवीत्। शीघ्रमानय सौमित्रिं लक्ष्मणं शुभलक्षणं, भरतं च महाभागं शत्रुघ्नमपराजितम्। रामस्य वचनं श्रुत्वा द्वास्थो मूर्ध्नि कृताञ्जलिः, लक्ष्मणस्य गृहं गत्वा प्रविवेशानिवारितः। उवाच सुमहात्मानं वर्धयित्वा कृताञ्जलिः, द्रष्टुमिच्छति राजा त्वां, गम्यतां तत्र माचिरम्। बाढमित्येव सौमित्रिः कृत्वा राघवशासनं, प्राद्रवद् रथमारुह्य राघवस्य निवेशनम्। प्रयान्तं लक्ष्मणं दृष्ट्वा द्वास्थो भरतमन्तिकात् उवाच भरतं तत्र वर्धयित्वा कृताञ्जलिः। विनयावनतो भूत्वा राजा त्वां द्रष्टुमिच्छति, भरतस्तु वच श्रुत्वा द्वास्थाद् रामसमीरितम्। उत्पपातासनात्तूर्णं पद्भ्यामेव महाबलः, दृष्ट्वा प्रयान्तं भरतं त्वरमाणः कृताञ्जलिः। शत्रुघ्नभवनं गत्वा ततो वाक्यमुवाच, एह्यागच्छ रघुश्रेष्ठ राजा त्वां द्रष्टुमिच्छति। गतो हि लक्ष्मणः पूर्वं भरतश्च महायशाः, श्रुत्वा तु वचनं तस्य शत्रुघ्नः परमासनात्। शिरसा वन्द्यधरणीं प्रययौ यत्र राघवः, द्वास्थस्त्वागम्य रामाय सर्वानेव कृताञ्जलिः। निवेदयामास तथा भ्रातॄन् स्वान् समुपस्थितान्, कुमारानागतान् श्रुत्वा चिन्ताव्याकुलितेन्द्रियः। अवाङ्मुखो दीनमना द्वास्थं वचनमब्रवीत्, प्रवेशय कुमारांस्त्वं मत्समीपं त्वरान्वितः। एतेषु जीवितं मह्य मेते प्राणाः प्रिया मम, आज्ञप्तास्तु नरेन्द्रेण कुमाराः शुक्लवाससः। प्रौहाः प्राञ्जलयो भूत्वा बिभिषुस्ते समाहिताः, ते तु दृष्ट्वा मुखं तस्य सग्रहं शशिनं यथा। सन्ध्यागतमिवादित्यं प्रभया परिवर्जितं, बाष्पपूर्णे च नयने दृष्ट्वा रामस्य धीमतः। हतशोभं यथा पद्मं मुखं वीक्ष्य च तस्य ते, ततोऽभिवाद्य त्वरिताः पादौ रामस्य मूर्धभिः। तस्थुः समाहिताः सर्वे, रामस्त्वश्रूण्यवर्तयत्। तान् परिष्वज्य बाहुभ्या मुत्थाप्य च महाबलः, आसनेश्वासतेत्युक्त्वा ततो वाक्यं जगादः। भवन्तो मम सर्वस्वं, भवन्तो जीवितं मम, भवद्भिश्च कृतं राज्यं पालयामि नरेश्वराः। भवन्तः कृतशास्त्रार्था बुद्ध्या च परिनिष्ठिताः,
संभूय च मदर्थोय मन्वेष्टव्यो नरेश्वराः। यथा वदति काकुस्थे अवधानपरायणाः उद्विग्नमनसः सर्वे किं नु राजाभिधास्यति। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे चतुश्चत्वारिंशत् सर्गः।